शिवे शृङ्गाराद्रा तदिदरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेरा ते मयि जननि सकरुणा गदे कर्णाभ्यर्णं गरुद इव पक्ष्माणि दधति पुराम्भेत्तुश्चित्तप्रशमरसविद्रावणभले इमे नेत्रे गोत्राधरपदिकुलोत्तं सकलिके तवा कर्णाकृष्टस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यधिकरिदलीलाञ्जनतया विभादित्वन्नेत्रत्रितयमिदमीशानदयि दे पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजःसत्त्वं बिभ्रद तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवळश्यामरुजिभिः नदश्योणो गङ्गा तपनतनयेदि ध्रुवममु त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं यादि जगति तवेत्याहुस्सन्दो धरणिधरराजन्यतनये राजन्यतनये। जातं जगदिदमशेषं प्रलयतः परित्रादुं शङ्गे परिहृदनिमेषास्तव दृशः तव पर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाः शभरिकाः इयं च श्रीर्बद्धच्छदपुडकवाटं कुवलयं जहादिप्रत्यूषे निशिचविघटय्यप्रविशति दृशा द्रागीयस्य दरदलितनीलोल्पलरु च दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वनेवाहर्म्येव समकरनिपातो हिमकरः अरालं ते पालीयुगलमगराजन्यतनये न केषामाधत्ते तिरश्चीनो यत्र श्रवणपथमुल्लंघ्यविलसन् अपाङ्गव्यासं गो दिशदि शरसन्धानधिषणाम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मधरथम् यमारुह्यदृह्यत्यवनिरधमर्केन्दुचरणं महावीरो मारः प्रमथपदये सज्जिदवदे। सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्द्या शर्वाणि श्रवणचुलुगाभ्यां विरलम् चमत्कारश्लाघाचलिदशिरसः कुण्डलगणु झणत्कारैस्तारैः प्रतिभजनमाचष्ट इव ते